कर्मफलङ्कार्यं कर्म करोति यः स्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासी Sí. Y... yeah, yeah. पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुनवाच यो योगस्त्वया प्रोक्तः साम्येन मधुसूदनम् एकस्याहं न पश्यामि च जलत्वा स्थितिं स्थिरां संशयं महाकावो मनो दुर्निग्रहचलम् अभ्यासेन तु भौतेय वैराग्ये न च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे पतिः श्वशिरात्मना तु यतता शक्त्यो वातुमुपायतः अर्जुन उवाच अयतिश्रद्धयो यो यत्मानसः अप्राप्त्योगसंसिद्धिन् आगति कृष्णवच्छति कृच्छिन्नो हयरे भ्रण्डश्चिन्ना कृवनाश्यति प्रकृतिष्टो महाबाहो विमूढो ब्रह्मभक्वित् हे तन्मे संशयं कृष्ण चे चेत् तु रहस्यशेषतः वदन्त्यसंशयस्यास्य चेत् ुपपद्यते श्रीभगवानुवाच पार्थ नैवेहनामुद्रविनाशस्तस्य विद्यते न हि कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतान् लोकान् रुषित्वा शाश्वती समाः शुचीनां श्रीमताङ्गेः योगम् दृष्टो अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतर लोके जन्म यीदृशं तत्र तं बुद्धिसंयोग लभते पौर्वदेहिकं यतते चततो ततो भूयस्संसिद्धौ कुरु ोगस्य शब्दप्रथमातिवर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धकिल्बुषः अनेकजन्म संसिद्धस्ततो याति पराङ्म् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भव सर्वेषां आत्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे असह्यमय